विघ्नविनाशाय सर्वसिद्धि प्रत्योद्भवाय नानासुगन्धपुष्पाणि जटाकालभवानि च समर्पितं मया भक्त्या कुसुमाञ्जलि ॐ चन्द्रमा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्देवैः सङ्गपदक्रमोपनिषदे गायन्ति सामगा ॐ ध्यानावस्थिते जगते न मनसा पश्यन्ति यं योगिनः यस्यन्तन्न विदुषुरासुरगणा देवाय तस्मै नमः देवाय तस्मै नमः उग्राद्रौ शङ्खमध्ये षट्दलकमले रत्नसिंहासनस्थः सर्वालङ्कारयुक्तं नवधनर्चियो संयुक्तं चक्रेजः ॐ भद्राय वामभागीरथचरणयुतं ब्रह्मारुद्रेन्द्रवन्द्यं वेदानां सारमिषं स्वयं ब्रह्मदारो नमामि दारुं ब्रह्मा नमामि ॐ अज्ञातकोटिविभागराभवनिशं शङ्खं गदां च पङ्कजं चक्रं बिभ्रितविन्दिरावसुमती संसदे पुरुषोदयम् ॐ कोटिरङ्गधहारकुण्डलं पीताम्बरं कौस्तुभं विश्वधारं स्वभक्षशिरसा श्रीवत्सचिह्नं भजे।